गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। ओम श्री राधा कृष्णाभ्याम नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते द्वितीये स्कन्धे अथ अष्टमो अध्यायः। राजोवाच ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राह नारदो देवदर्शनः। एतद्वेदितुमिच्छामि तत्त्वं वेदविदाम्बर हरेरद्भुतवीर्यस्य कथालोकसुमङ्गलाः। कथयस्व महाभाग यथाहं खिलात्मनि कृष्णे निवेश्य निस्सङ्गं मनस्त्यक्षे कलेवरं। शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितं कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहं धुनोति समलं कृष्णः सलिलस्य यथा शरत्। धौतात्मा पुरुषः कृष्ण पादमूलं न मुञ्चति मुक्त सर्वपरिक्लेशः पान्थः स्वशरणं यथा यदधातुमतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद् यदुदरात् पद्मं लोकसंस्थानलक्षणं यावानयं वै पुरुष इयतावयवैः पृथक् तावान् साविति प्रोक्तः संस्थावयववानिव अजः सृजति भूतानि भूतात्मा यदनुग्रहात् ददृशेयेन तद्रूपं नाभिपद्मसमुद्भवः स चापि यत्र पुरुषो विश्वस्थित्युद्भवाप्ययः मुक्त्वात्ममायां मायेशः सेते सर्वगुहाशयः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः लोकैर्मुष्यावयवाः सपालैरिति शुश्रुम् यावान् कल्पो विकल्पो वा यथा कालोऽनुमीयते भूतभव्यभवच्छब्द आयुर्मानं च यत्सतः कालस्यानुगतिर्या तु लक्ष्यतेऽन्विबृहत्यपि यावत्यः कर्मगतयो यादृशीर्द्विजसत्तम यस्मिन् कर्म समावायो यथा येनोपगृह्यते गुणानां गुणिनां चैव परिणामम् अभीप्सितां भूपातालकुभ्यों ग्रहणनक्षत्रभूभृताम्। भूपातालककुभ्यों ग्रहनक्षत्रभूभृतां सरित्समुद्रद्वीपानां सम्भवश्चैतदोकसां प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः महतां चानुचरितं वर्णाश्रमविनिश्चयः युगानि युगमानं च धर्मो यश्च युगे युगे अवतारानुचरितं यदाश्चर्यतमं हरेः।
यदाश्चर्यतमं हरेः नृणां साधारणो धर्मः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च धर्मः कृच्छ्रेषु जीवितां तत्त्वानां परिसङ्ख्यानं लक्षणं हेतुलक्षणम् पुरुषाराधनविधिर्योगस्य आध्यात्मिकस्य च योगेश्वरै ऐश्वर्ये गतिर्लिङ्गभिङ्गस्तु योगिनां वेदोपवेदधर्माणाम् इतिहासपुराणयोः सम्प्लवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः यश्चानुसायिनां सर्गः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विसृज्य वा यथा मायाम् उदास्ते साक्षिवद्विभु सर्वमेतच्च भगवन् पृच्छते मेऽनुपूर्वशः तत्त्वतोऽर्हस्युदाहर्तुं प्रपन्नाय महामुने अत्र प्रमाणं हि भवान् परमेष्ठीयतात्मभूः परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजैः कृतं न मे शवः परायन्ति ब्रह्मन्न सदनादमि न मे शवः परायन्ति ब्रह्मन्न नश्नादमि पिबतोच्युत पीयूषम् अन्यत्र कुपिताद्विजात्। श्रुतवाच स उपामन्त्रितो राज्ञा कथायामिति सत्पतेः ब्रह्मरातो भृशं प्रीतो विष्णुरातेन संसदि प्राह भागवतं नाम पुराणं ब्रह्मसंहितं ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपागते यद् यत् परीक्षिदृषभः पाण्डूनामनुपृच्छति आनुपूर्वेण तत्सर्वम् आख्यातुम् उपचक्रमे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीये स्कन्धे प्रश्नविधिर्नाम अष्टमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ नवमो अध्यायः। श्री शुक उवाच आत्ममायामृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा बहुरूप इवा भाति मायया बहुरूपया रममाणो गुणेश्वस्या ममाहमिति मन्यते यर्हि भावमहिम्नि स्वे परस्मिन् कालमाययोः रमेत गतसम्मोहस्त्यक्तोदास्ते तदोभयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवान्नृतं ब्रह्मणे दर्शयन् रूपं व्यलीकव्रताद्रतः स आदिदेवो जगतां परो गुरुः स्वधिन्यमास्थाय शिश्रक्षयैक्षत तां नाध्यगच्छद दृशमत्र सम्मतां प्रपञ्चनिर्माणविधिर्यया भवेत् सचिन्तयन् द्वैक्षरमेकदाम्भ उपाशृणोति दुर्गति द्विवर्गदितं वचो विभुः सचिन्तयन् द्वैक्षरमेकदाम्भः युपाशृणोद द्विगर्दितं वचो विभुः स्पर्शेषु यत् षोडशमेकविंशं निष्किञ्चनानां नृपयद्धनं विदुः निशम्य तद्वक्त्रदिद्रक्षयादिशो विलोक्य तत्रान्यद् पश्यमानः
स्वधिष्ण्यमास्थाय विमृश्य तद्धितं तपस्युपादिष्ट इवादधे मनः दिव्यं सहस्राब्दम् अमोघदर्शनो जितानिलात्मा विजितो भयेन्द्रियः अतप्यत स्माखिललोकतापनं तपस्तपीयास्तपतां समाहितः तस्मै स्वलोकं भगवान् सभाजितः सन्दर्शयामास परं न यत्परम् व्यपेत संक्लेश विमोह साध्वशं स्वदृष्टबद्भिर्विबुधैरभीष्टितुं प्रवर्तते यत्र रजस्तमस्तयोः सत्वं च मिश्रं न च कालविक्रमः न यत्र माया किमुता परे हरेरनुव्रता यत्र सुरासुरार्चिताः श्यामावदाताः सत्पत्रलोचनाः पिसङ्गवस्त्राः सुरुचाः सुपेशसाः सर्वे चतुर्बाहव उन्मिषन्मणि प्रवेकनिष्काभरणाः सुवर्चसाः प्रवालवैदूर्ये मृणालवर्चसाः परिस्फुरत्कुण्डलमौलिमालिनः भ्राजिष्णुभिर्यः परितो विराजिते लसद्विमानाबलभिर्महात्मनां विद्योत्तमानः प्रमदोत्तमाद्युभिः सविद्युद्भ्रावलिभिर्यथा नभः श्रीर्यत्र रूपिण्य उरुगाय पादयोः करोति मानं बहुधा विभूतिभिः प्रेङ्खं श्रिताया कुसुमाकरानुगैर्विगीयमाना प्रियकर्म गायति ददर्श तत्राखिल सात्वतां पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्द प्रबलार्हणादिभिः स्वपार्षदमुख्यै परिसेवितं विभुं भृत्यै प्रसादाभिमुखं द्रगाशवं प्रसन्नहासारुणलोचनानां किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया भृत्यै प्रसादाभिमुखं द्रगाशवं प्रसन्नहासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अध्यर्हणीयासन्मास्थितं परं वृत्तं चतुष्षोडशपञ्चशक्तिभिः युक्तं भगैः स्वरितरत्रचाध्रुवैः स्व एव धामन् रममाणमीश्वरं तद्दर्शनाह्लादपरिप्लुतान्तरो हृष्यतनुः प्रेमभराश्रुलोचनः ननाम पादाम्बुजमस्य विश्वसृग् यत् पारमहंसेन पथाधिगम्यते तं प्रीयमाणं समुपस्थितं तदा प्रजाविसर्गे निजशासनार्हणं बभास स्मितशोचिषा गिरा प्रियः प्रियं प्रीतमनाः करे स्पृशन्। श्री भगवान उवाच त्वयाहं तोषितः सम्यग् वेदगर्भश्रीस्रक्षया चिरं भृतेन तपसा दुस्तोषः कूटयोगिनां वरं वरै भद्रं ते वरेशं माभिवाञ्छितं ब्रह्मश्रेयः परिश्रामः पुंसो मद्दर्शनावधिः मनीषितानुभावोऽयं मम लोकावलोकनं यदुपसृतिरहसि चकर्थ परमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् आत्माहं तपसो नघ सृजामि तपसैवेदं गृह्णामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुश्चरं तपः। ब्रह्मोवाच भगवन् सर्वभूतानाम् अध्यक्षोऽवस्थितो गुहां वेदह्या प्रतिरुद्धेन
प्रज्ञानेन चिकीर्षितं तथापि नाथमानस्य नाथनाथैनाथितं परावरे यथा रूपे जानीयां ते त्वरूपिणः यथात्ममायायोगेन नानाशक्त्युपबृंहितं विलुम्पन् विसृजन् गृह्णन् बिभ्रदात्मानमात्मना क्रीडस्य मोघसङ्कल्प ऊर्णनाभिर्यथोर्णुते तथा तद्विषयां धेहि मनीषां मयि माधव भगवच्छिक्षितमहं करवाणि यतीन्द्रितः भगवत् इच्छितम् अहं करवाणि यतीन्द्रितः नेहमानः प्रजासर्गं बध्येयं यदनुग्रहात् यावत् सखा सख्युरिवेशिते कृतः प्रजाविसर्गे विभजामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नद्य मदोजमानिनः। श्री भगवान उवाच ज्ञानं परं गुह्यं मे यद् विज्ञानसमन्वितं सरहस्यं तदङ्गं च ग्रहाणगदितं मया यावानहं यथा भावो यद् रूपगुणकर्मकः तथैव तत्तु विज्ञानम् अस्तु ते मदनुग्रहात् अहमेवाशमेवाग्रे नान्यद् यत् सदशतपरं पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहं ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्तु जिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा एतन्मतं समातिष्ठ परमेण समाधिना भवान् कल्पविकल्पेषु न विमुह्यति कर्हिचित्। श्री शुक उवाच सम्प्रदिश्यैवं जनानां परमेष्ठिनं पश्यतस्तस्य तद्रूपम् आत्मनोऽन्यरुणद्धरिः अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः सर्वभूतमयो विश्वं ससर्जेदं सपूर्ववत् प्रजापतिर्धर्मपतिरेकदा नियमान् भद्रं प्रजानामन्विच्छन् नातिष्ठत् स्वार्थकाम्यया तं नारदः प्रियतमो रिक्तादानामनुव्रतः शुश्रूषमाणः शीलेन प्रश्रयेण दमेन च मायां विवदिशन् विष्णोर्मायेशस्य महामुनिः महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टं निशाम्य पितरं लोकानां प्रपितामहं देवर्षिः परिपप्रच्छ भवान्यन्मानुपृच्छते तस्मा इदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत नारदः प्राह मुनये सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमं व्यासायम् इत तेजसे यदुताहं त्वया पृष्टो वैराजात् पुरुषादिदं यथासीत् तदुपाख्यास्ये प्रश्नान् अन्याश्च कृतश्नसः
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीये स्कन्धे नवमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ दशमो अध्यायः। श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूर्तयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा भूतमात्रेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद् विसर्गः पौरुषः स्मृतः स्थितिर्वैकुण्ठे विजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः अवतारानुचरितं हरेश्चास्यानुवर्तिनाम् सतामीश कथाः प्रोक्ता नानाख्यानोपबृंहिता निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाध्यवशीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः यस्त्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः एकमेकतराभावो एकम् एकतराभावे यदा नोपलभामहे तृतीयं तत्त्रयो वेद स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्ये यदासौ स विनिर्गतः आत्मनोऽयन् मनविच्छन् नपोस्त्राक्षिक्षुचिः शुचिः तास्ववात्सीत् स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानात्वमन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत् त्रिधा अधिदैवं यथा अध्यात्मम् अधिभूतमिति प्रभु यथैकं पौरुषं वीर्यं त्रिधा भिद्यते तच्छृणु अन्तः शरीर आकाशात् पुरुषस्य विचेष्टतः ओजः सहो बलं यज्ञे ततः प्राणो महानशुः अनुप्राणान्ति ये प्राणाः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तं पानन्ति नरदेवमिवानुगाः प्राणेन क्षिपताक्षुत त्र्यडन्तरा जायते प्रभो पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो यज्ञे जिह्वया योऽधिगम्यते विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्यहृतं तयोः जले वै तस्य शुचिरं निरोधः समजायत नासिके निर्विद्येतां दोधूयति नभस्वति तत्र वायुर्गन्धबहो घ्राणो नसि जिघ्रक्षतः यदात्मनि निरालोकम् आत्मानं च दिद्रक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्विभाति
चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिरात्मनस्तज्जिघ्रक्षतः कर्णौ च निरभिद्येतां दिशः श्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्ये लघुगुरुवोष्णशीततां जिघ्रक्षत्स्त्वङ्गनिर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातस्त्वचालब्धगुणो वृतः हस्तौ रुरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आदानम् उभयाश्रयं गतिं जिगीषतः पादौ रुरुहातेऽभिकामिकां यद्भ्यां यज्ञः स्वयं हव्यं कर्मभिः क्रियते नृभिः निर्विद्यत्सिष्णो वै प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् ओश्रिषक्षोर्धातुमलं निर्विद्यत वै गुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आशिश्रप्सोः पुरः पुर्या नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राश्च तयोः तुष्टिपुष्टिस्तदाश्रये निदिध्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च त्वक्चर्ममासरुधिरम् एदो मज्जा स्थिधातवः भूम्यप्तेजोमयाः सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद् रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावर्णैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः सवाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते सकर्मा कर्म कः परः प्रजापतीन् मनून् देवान् नृसीन् पितृगणान् पृथक् सिद्धचारण गन्धर्वान् विद्याधरासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् ग्रहानपि खगन्मृगान् पशून् वृक्षान् गिरीन्द्रपसरीसृपान् द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला मिश्राः कर्मणां गतयस्त्विमाः सत्त्वं रजस्तम इति त्रिस्रः सुरनरकाः तत्राप्येकैकशो राजन् विद्यन्ते गतयस्त्रिधा यदैकैकतरोऽन्याभ्यां स्वभाव उपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यङ्गनरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत् सृष्टमिदमात्मनः
सन्नियच्छति कालेन घनानीकमिवानिलः। इत्थं भावेन कथितो भगवान् भगवत्तमः। नेत्थं भावेन हि परं द्रष्टुमर्हन्ति शूरयः। नास्य कर्मणि जन्मादौ परस्यानुविधीयते। कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत्। अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः। विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः। परिमाणं च कालस्य कल्पलक्षणविग्रहं यथा पुरस्ताद् व्याख्यास्ये पाद्यं कल्पमथो शृणु। शौनक उवाच। यदाह नो भवान् सूत छत्ता भागवतोत्तमः चचार तीर्थानि भुवस्त्यक्त्वा बधून् सुदुस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽध्यात्मसंश्रितः। यद्वा सा भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः। ब्रूहि नस्तदिदं सौम्ये विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः। सूत उवाच। राजा परीक्षिता पृष्टो यद्वोचन् महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः। इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रयां पारमहंस्यां संहितायां द्वितीये स्कन्धे पुरुषसंस्थानुवर्णनं नाम 10मो अध्यायः। इति द्वितीयः स्कन्धः सम्पूर्णं। हरि ओं तत्सत्। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पितं। बोलो वृंदावन बिहारी लाल की जय। श्री सुखदेव जी महाराज की जय। अपने गुरु माता पिता की जय। आज के आनंद की जय। व्यास जी महाराज की जय। जय जय श्री सीताराम। सब संतन की जय, सब भक्तन की जय। जय जय श्री राधे। हर हर महादेव।